श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। गुरुभ्यस्तद्गुरुभ्यश्च नमो वाकमधीमहे वृणीमहे च तत्राद्यौ दम्पती जगतां पती। श्री न्यायसिद्धाञ्जनाख्यस्य ग्रन्थस्य विवरणं यथामति कर्तुं प्रयत्यते। इदं विदितमेव सर्वेषां। श्रीन्यायसिद्धाञ्जनं नाम विशिष्टाद्वैतसिद्धान्तप्रमेयसङ्ग्राहकः ग्रन्थः विशिष्टं स्थानं भजते इति। अयञ्च ग्रन्थः कवितार्किकसिंहैः सर्वतन्त्रस्वतन्त्रैः श्रीमद्वेदान्तदेशिकचरणैः विरचितः। अस्मिन् ग्रन्थे विशिष्टाद्वैतमतसिद्धप्रमेयानां निष्कर्षः क्रियते। अयमेव अत्र सिद्धान्तः इति शृङ्गग्राहिकया सिद्धान्तार्थान् पठितॄणां हृदि प्रतिष्ठाप्य तदुपरि विचारः प्रस्तूयते अस्मिन् ग्रन्थे। केषुचित् ग्रन्थेषु विपुलविचारानन्तरमेव सिद्धान्तस्य कथनं भवति। अत्र तु आदावेव सिद्धान्तः प्रतिपाद्यते, ततः परं विचारः क्रियते इति सिद्धान्तस्य ग्रहणं सुकरं भवति। अयम् एकः प्रकरणग्रन्थः। इतः प्राक् आचार्यैः न्यायपरिशुद्धिः नाम ग्रन्थः विरचितः। स च ग्रन्थः प्रमाणविचारेदम्परः। तस्मिन् प्रमाणग्रन्थे यादृशप्रमेयावष्टम्भप्रवृत्तत्वं युज्यते तत् प्रमेयं तत्रैव ग्रन्थे सङ्ग्रहेण प्रतिपादितम्। अत्र च श्रीन्यायसिद्धाञ्जने ग्रन्थे तदेव प्रमेयं तर्कैः सुविशदं दर्शयितुं ग्रन्थकाराणां व्यापृतिः भवति। न्यायः नाम परार्थानुमानं। युक्त्या कस्यचित् अर्थस्य स्थापनार्थम् अवश्यम् अपेक्षितः वाक्यराशिः। षोडशपदार्थ्यां न्यायसूत्रे अवयवशब्देन निर्दिष्टः यः अपेक्षित अवयवसमुदायः स एव न्यायशब्दस्य मुख्यार्थः। तदर्थं न्यायदर्शनं प्रवृत्तं, किन्तु तत् श्रुतिविरुद्धमेव कणादोक्तं प्रमेयजातम् इति शारीरके स्पष्टं निरूपितम्। अतः तदनुसरणम् अयुक्तम् इति न्यायपरिशुद्धौ सर्वत्र शारीरकप्रमेयम् उदाहृत्य प्रमाणविचारः कृतः। तस्मिन् ग्रन्थे साङ्गे न्याये प्राधान्येन निरूपिते सति तदधिगम्यं यत् प्रमेयं तस्य शोधनार्थं प्रणीतः अयं न्यायसिद्धाञ्जनं नाम ग्रन्थः। अस्मिन् ग्रन्थे 6 परिच्छेदाः विलसन्ति। आदौ जडद्रव्यपरिच्छेदः, ततः जीवपरिच्छेदः, ततः ईश्वरपरिच्छेदः, ततः नित्यविभूतिपरिच्छेदः, ततः बुद्धिपरिच्छेदः, ततश्च अद्रव्यपरिच्छेदः इति परिच्छेदषट्कघटितः अयं ग्रन्थः। तत्र आदौ मङ्गलश्लोकः। श्रीमद्वेङ्कटनायकः श्रुतिशिरस्तात्पर्यपर्याप्तधीः लब्धार्थो वरदार्यपादरसिकात् रामानुजाचार्यतः बालानाम् अतिवेलमोहपटलावष्टम्भसीददृशां सम्यक् तत्त्वनिरीक्षणाय तनुते सत्तर्कसिद्धाञ्जनम् इति। प्रारिप्सितस्य अस्य प्रकरणग्रन्थस्य निर्विघ्नपरिसमाप्त्यर्थं स्मृतिप्राप्तम् एवं आचारप्राप्तञ्च मङ्गलम् आचरन्ति ग्रन्थकृतः आचार्याः। इदञ्च मङ्गलं स्वाचार्यादिस्मरणरूपं भवति। अस्मिन्नेव मङ्गलपद्ये प्रेक्षावतां विवेचकानां ग्रन्थाध्ययने प्रवृत्त्यर्थं विषयः प्रयोजनम् अधिकारी चेति
एतत्त्रयं प्रदर्शितमस्ति। एवम् अस्य ग्रन्थस्य इतरग्रन्थवैलक्षण्यमपि दर्शितं भवति। इतरग्रन्थतः अस्य ग्रन्थस्य वैलक्षण्यं केन हेतुना इति चेत् सम्प्रदायाभिज्ञप्राज्ञकर्तृकत्वेन हेतुना। वेदान्तसम्प्रदाये यः अभिज्ञः प्राज्ञः अयमाचार्यः तत्कर्तृकत्वात् अस्य ग्रन्थस्य ग्रन्थान्तरैः अगतार्थत्वम् अपि दर्शितं भवति मङ्गलपद्ये एव। आदौ श्रीमद्वेङ्कटनायकः सत्तर्कसिद्धाञ्जनं तनुते इति वाक्यं। वेङ्कटनायकः इति ग्रन्थकाराणां नाम। श्रीमत्वं तत्र विशेषणं। सा हि श्रीरमृता सतां ऋचः सामानियजूगुंषी सा हि श्रीरमृता सताम् इति पठिता ज्ञानसम्पत् एव अत्र श्रीशब्देन विवक्षिता। मतुप् भूम्नि अतिशायने च भवति। भूमनिन्दा प्रशंसासु नित्ययोगेतिशायने संसर्गेऽस्ति विवक्षायां भवन्ति मतुबादयः इति अभियुक्तोक्तिः। अत्र भूमा नाम प्राचुर्यम्, अतिशायनं नाम उत्कर्षः। अर्थद्वयमपि अत्र विवक्षितं मतुपा। अतः श्रीमान् वेङ्कटनायकनामा आचार्यः सत्तर्कसिद्धाञ्जनं तनुते इति। ग्रन्थकर्ता पुनः कीदृशः इति चेत् श्रुतिशिरस्तात्पर्यपर्याप्तधीः। श्रुतिशिरसि श्रुतिशिरसः यत् तात्पर्यं श्रुतिशिरस्तात्पर्यं। श्रुतिशिरः वेदान्तः। वेदान्ततात्पर्ये पर्याप्ता धीः यस्य इति बहुव्रीहिः। पर्याप्ता धीः नाम कार्त्स्न्येन तादृशतात्पर्यं विषयीकुर्वाणा धीः इत्यर्थः। एवञ्च वेदान्ततात्पर्यं कार्त्स्न्येन विषयीकुर्वाणा बुद्धिः यस्य भवति सः श्रुतिशिरस्तात्पर्यपर्याप्तधीः। एवं बालानाम् अतिवेलमोहपटलावष्टम्भसीददृशाम् इत्यतः पूर्वं विशेषणान्तरमस्ति। लब्धार्थः वरदार्यपादरसिकात् रामानुजाचार्यतः इति। ग्रन्थकाराणां ये गुरवः तेषां नाम रामानुजाचार्याः इति। आत्रेयरामानुजाचार्याः ते च वात्स्यवरदार्याणां शिष्याः। अतः वरदार्यपादरसिकात् रामानुजाचार्यतः स्वाचार्यात् लब्धार्थः अधिगतः अर्थः येन सः ग्रन्थकारः तादृशः भवति। बालानाम् अतिवेलमोहपटलावष्टम्भसीददृशां सम्यक् तत्त्वनिरीक्षणाय तनुते सत्तर्कसिद्धाञ्जनम् इति। अत्र बालानाम् इति इत्यादि यदुक्तं तत् सिद्धाञ्जनग्रन्थ उभयसाधारणं भवति। अस्य ग्रन्थस्य न्यायसिद्धाञ्जनमिति नाम कुतः कृतं? यथा प्राक्तनग्रन्थस्य न्यायपरिशुद्धिः इति नाम कृतं तथा अत्र प्रमेयपरिशुद्धिः इत्येव नाम निर्देष्टुम् उचितं। कुतः न्यायसिद्धाञ्जनम् इति नाम कृतम् इति चेत् अस्मिन् ग्रन्थे प्रमेयनिष्कर्षः करणीयः। प्रमेयनिष्कर्षश्च प्रमाणेन भवति। उपनिषत् पुराण पञ्चरात्रादि प्रमाणैः प्रमेयनिष्कर्षः क्रियते। तत्र इति कर्तव्यताभूतः तर्कः। न्यायपरिशुद्धि लक्षित परीक्षित प्रकाराः सन्न्यायाः एव चक्षुषः सिद्धाञ्जनमिव प्रमाणस्य उपकारकाः भवन्ति। अतः तादृशन्यायमुखेन एव प्रमेयम् अधिगन्तव्यम्। अतः सिद्धाञ्जनम् इति नामकृतम्। अञ्जनमपि किञ्चित् अन्यथा ज्ञानं जनयति। यथा मण्डूकवसाञ्जनं वंशे उरगादिभ्रमं जनयति। इदं तु न तादृशम्। अतः सिद्धाञ्जनम् इति उक्तम्। बालानाम् अतिवेलमोहपटलावष्टम्भसीददृशाम् इति विशेषणस्य ग्रन्थेपि योजनं कर्तव्यं, सिद्धाञ्जनेपि योजनं कर्तव्यं। बालाः नाम भाष्यादि गहनग्रन्थेषु परिश्रम अशक्ताः किन्तु ग्रहणधारणपटवः।
तादृशानाम् अतिवेल मोहजनकः यः नेत्ररोगविशेषः तत्सम्बन्धेन सीदन्त्यः दृशः नेत्राणि येषां तेषां सम्यक् तत्त्वनिरीक्षणार्थं सिद्धाञ्जनं तनुते इति। सिद्धाञ्जनपक्षे आदौ अर्थः वर्ण्यते। अतिवेलमोहशब्देन बहुविधमोहजनकत्वं लभ्यते अथवा दुस्तरमोहजनकत्वं लभ्यते। अतिवेलः मोहः यस्मात् इति व्युत्पत्तिः। तया व्युत्पत्त्या अतिवेलमोहशब्देन बहुविधमोहजनकत्वं लभ्यते। तादृशमोहजनकः यः नेत्ररोगविशेषः पटलाख्यः तत्सम्बन्धेन सीदन्त्यः यथावस्थित अर्थग्रहण असमर्थाः दृशः नेत्राणि येषां तेषां सम्यक् तत्त्वनिरीक्षणाय सिद्धाञ्जनं तनुते। ग्रन्थपक्षे एवं योजनीयम्। अतिवेलानां मोहानां भ्रमाणां पटलस्य समूहस्य संसर्गेण सीदन्त्यः दृशः बुद्धयः सीदन्त्यः तत्त्वविषयीकरण असमर्थाः दृशः बुद्धयः येषां तेषां जनानां सम्यक् तत्त्वनिरीक्षणाय प्रमात्मकतत्त्वनिर्णयाय अथवा दृढतरतत्त्वज्ञानाय सत्तर्कसिद्धाञ्जनं तनुते इति। अनेन न्यायसिद्धाञ्जनग्रन्थस्य सिद्धाञ्जनसादृश्यम् उक्तं भवति। अतिवेलमोहपटलनिवृत्तिपूर्वकं यत् सम्यक् तत्त्वनिरीक्षणं तत्साधनत्वं यथा सिद्धाञ्जने भवति तथा अस्मिन् ग्रन्थेऽपि भवति। अतः तद्व्यपदेशन्यायेन श्येनेन अभिचरन् यजेत इत्यादौ श्येनादि नाम यथा यागस्य भवति तथा इदं सिद्धाञ्जनमिति नाम अस्य ग्रन्थस्य भवति इति अभिप्रायः। सम्यक् तत्त्वज्ञानाय अस्य ग्रन्थस्य प्रणयनं भवतु, किन्तु सम्यक् तत्त्वज्ञानं पूर्वाचार्यग्रन्थैः एव लब्धुं शक्यते। अतः किमर्थम् अस्य अपूर्वस्य ग्रन्थस्य निर्माणम् इति शङ्कायाम् उच्यते। सदसत् भूमिकाभेदैः तत्तत्सिद्धान्तनाटकैः उपप्लुतस्य तत्त्वस्य शुद्ध्यर्थोऽयम् उपक्रमः इति। तत्त्वं नाम प्रमितं। प्रमितं वस्तु अनारोपितं प्रमितं वस्तु तत्त्वमिति उच्यते। तत्त्वम् उपप्लुतं भवति। उपप्लवः नाम अन्यथा प्रतिपत्त्यादि विषयत्वम्। अन्यथा प्रतिपत्ति विषयीकृतं भवति अथवा संशयविषयीभूतं भवति तत्त्वं। तादृशस्य तत्त्वस्य शुद्ध्यर्थः अयम् आरम्भः। शुद्धिः नाम अन्यथा प्रतिपत्त्यादि निवृत्तिः। तदर्थम् अयम् आरम्भः इति उच्यते। तत्त्वस्य उपप्लवः कस्मात् जातः इति चेत् परेषां वाद्यन्तराणां ये सिद्धान्ताः भवन्ति तैरेव सिद्धान्तैः नाटकरूपितैः तत्त्वम् उपप्लुतम् इति उच्यते। नाटकत्वेन रूपणं सिद्धान्तानां क्रियते अन्यथा प्रतिपत्तिहेतुत्वात्। तानि नाटकानि कीदृशानि? सदसद्भूमिका भेदैः नाटकैः इति उच्यते। सदसद्भूमिका रूपाणि नाटकानि। भूमिका नाम इतिवृत्तं, कथाशरीररूपम् इतिवृत्तं। भूमिकाभेदः इत्युक्ते भूमिकायाः वैविध्यं। भूमिका त्रिविधा उक्ता। इतिवृत्तं त्रिविधं, प्रख्यातम् उत्पाद्यं मिश्रञ्च इति। अत्र सद्भूमिका का असद्भूमिका का चेत् प्रख्यात इतिवृत्तस्यैव क्वचित् रसाद्यानुगुण्यात् अन्यथाकरणम् अङ्गीकृतम् आलङ्कारिकैः। अतः तदभिप्रायेण अत्र असच्छब्दः प्रयुक्तः। भूमिका नाम वेषपरिग्रहः। अनेन एतदुक्तं भवति तत्तत्पदार्थानाम् उपपादनं प्रमाणैः उपपत्तिभिश्च करणीयं। तत्र सद्भूमिका नाम विद्यमानपदार्थ उपपादनम्, असद्भूमिका नाम अविद्यमानपदार्थ उपपादनम्। अतः तादृश सदसद्भूमिका रूपैः तत्तत्सिद्धान्तनाटकैः अन्यथा प्रतिपत्त्यादि विषयीकृतं यत् तत्त्वं तस्य
शुद्ध्यर्थम् अन्यथा प्रतिपत्त्यादि निवृत्त्यर्थम् अयम् आरम्भः भवति इति। तथापि न्यायपरिशुद्धिग्रन्थे स्वयमेव आचार्यैः तत्त्वं शोधितं खलु, अतः अयम् उपक्रमः निरर्थक एव इति शङ्कायाम् अग्रिमश्लोकः पठ्यते। यत् न्यायपरिशुद्ध्यन्ते सङ्ग्रहेण प्रदर्शितं पुनः तत् विस्तरेण अत्र प्रमेयम् अभिदध्महे इति। सत्यं न्यायपरिशुद्धिग्रन्थस्य अन्ते प्रमेयं निरूपितं, किन्तु तत् सङ्ग्रहेण निरूपितम्। अत्र तु विस्तरेण तदेव प्रमेयं निरूप्यते। परपक्षनिराकरणादिपूर्वकं प्रमेयनिरूपणम् अत्र क्रियते इति विशेषः। तस्मात् अयम् उपक्रमः सफलः इति। तत्त्वम् उपप्लुतमिति उक्तं किल, तत् तत्त्वं किम् इति चेत् उच्यते अशेषचिदचित् प्रकारं ब्रह्म एकमेव तत्त्वम् इति। ब्रह्म एकमेव तत्त्वम्, औपनिषदं तत्त्वं ब्रह्म एकमेव, केवलं ब्रह्म न, किन्तु समस्तचेतनाचेतनविशिष्टं ब्रह्म। चिदचित् प्रकारम् इत्यस्य चेतनाचेतनविशिष्टम् इत्यर्थः। केन सम्बन्धेन चेतनाचेतनविशिष्टं भवति ब्रह्म इति चेत् विशिष्टाद्वैतसिद्धान्ते ब्रह्म सर्वस्य प्रपञ्चस्य शरीरी भवति, आत्मा भवति इति अङ्गीक्रियते। ब्रह्मणश्च प्रपञ्चः शरीरं, शरीरशरीरिणोः अपृथक् सिद्धिसम्बन्धः भवति। चिदचित् प्रकारम् इत्यस्य अपृथक् सिद्धिसम्बन्धेन चिदचिद्विशिष्टम् इत्यर्थः। ययोः अपृथक् सिद्धिः भवति तयोः अपृथक् सिद्धिसम्बन्धः स्वीक्रियते। अयुतसिद्धिः यत्र भवति तत्र अपृथक् सिद्धिसम्बन्धः स्वीक्रियते। अतः अशेषचेतनाचेतनविशिष्टम् अपृथक् सिद्धिसम्बन्धेन अशेषचेतनाचेतनविशिष्टं ब्रह्म एकमेव तत्त्वम् इति उक्तं भवति। कथमिदम् उपपद्यते इति शङ्का क्रियते। यतः तत्त्वमेको महायोगी हरिर्नारायणः परः इत्येव प्रतिपाद्यते। नेह नानास्ति किञ्चन इति भेदनिषेधोऽपि श्रूयते। अतः ब्रह्म एकमेव सत्यम्, इतरत्सर्वं मिथ्या इति प्रतीयते किल। अतः समस्तचेतनाचेतनविशिष्टं ब्रह्म एकमेव तत्त्वम् इति कथं युज्यते। विशेषणं मिथ्या भवति चेत् विशिष्टस्य तत्त्वरूपत्वं नैव सम्भवति। नेह नानास्ति किञ्चन इत्यादिभिः श्रुतिभिः भेदनिषेधात् ब्रह्म एकमेव तत्त्वम् इति अङ्गीकरणीयं। तथा च विशिष्टं ब्रह्म एकमेव तत्त्वम् इति कथनम् अयुक्तम् इति शङ्कायाम् अग्रिमवाक्यम् उच्यते। तत्र प्रकारप्रकारिणोः प्रकाराणाञ्च मिथः अत्यन्तभेदेऽपि विशिष्टैक्यादिविवक्षया एकत्वव्यपदेशः तदितरनिषेधश्च इति। श्रुतिषु एकत्वव्यपदेशोऽपि दृश्यते, इतरनिषेधोऽपि दृश्यते। तदुभयम् इदानीम् उपपादनीयं भवति। प्रकारप्रकारिणोः स्वरूपैक्यं विवक्षित्वा एकत्वं व्यपदिशति श्रुतिः इति न मन्तव्यं। प्रकारप्रकारिणोः अत्यन्तं भिन्नत्वात् प्रकारः प्रपञ्चः चेतनाचेतनवस्तुजातं, प्रकारी ब्रह्म, प्रकारविशिष्टं ब्रह्म एकम् इति विशिष्टस्य ऐक्यविवक्षया एव एकत्वव्यपदेशः। प्रकाराः परस्परं भिन्नाः, चेतनाः परस्परं भिन्नाः, अचेतनान्यपि परस्परं भिन्नानि, चेतनाचेतनयोरपि परस्परं भेदः अत्यन्तभेदः। एवं प्रकारप्रकारिणोः प्रपञ्चब्रह्मणोः अपि अत्यन्तभेदः वर्तते। तथापि एकत्वव्यपदेशः किन्निबन्धनः इति चेत् विशिष्टैक्यादिविवक्षया। अशेषचेतनाचेतनविशिष्टम् एकम्, अतः तस्य ऐक्यात् एकत्वव्यपदेशः। आदिपदमस्ति, आदिपदेन ब्रह्म अपृथक् सिद्धविशेषणतारहित
वस्त्वन्तर अभावः ग्राह्यः। सर्वं वस्तु ब्रह्मणि अपृथक् सिद्ध विशेषणं भवति। सर्वोऽपि प्रपञ्चः ब्रह्म विशेषणम् अपृथक् सिद्ध विशेषणं भवति। अपृथक् सिद्ध विशेषणता रहितं वस्त्वन्तरं नास्त्येव। ब्रह्म एकमेव अपृथक् सिद्ध विशेषणता रहितं। कुत्रापि अपृथक् सिद्ध विशेषणत्वं ब्रह्मणः नास्ति। ब्रह्म कुत्रापि न विशेषणम्। अतः ब्रह्म अपृथक् सिद्ध विशेषणता रहितं वस्त्वन्तरं नास्ति। तथा च विशिष्टैक्य विवक्षया एव एकत्व व्यपदेशः। इतर निषेधः कस्मात्? ब्रह्म अपृथक् सिद्ध विशेषणता रहित वस्त्वन्तरं नास्ति इति। नेह नानास्ति किञ्चन इत्यादि श्रुतिभिः ब्रह्मेतरस्य सर्वस्य न निषेधः क्रियते, किन्तु ब्रह्म अपृथक् सिद्ध विशेषणता रहित वस्त्वन्तर सामान्यस्य निषेधः एव क्रियते। सर्वमपि ब्रह्म अपृथक् सिद्धम् इत्यतः ब्रह्म अपृथक् सिद्ध विशेषणता वदेव भवति। सर्वं ब्रह्म अपृथक् सिद्ध विशेषणता रहितं वस्त्वन्तरं नास्ति। ब्रह्म अनात्मकं किञ्चित् नास्ति इत्यभिप्रायेणैव इतर निषेधः क्रियते इति तात्पर्यम्। अत्र उक्तं विशिष्टैक्यम् एव विशिष्टाद्वैतम् इति कथ्यते। शाङ्करैस्तावत् निर्विशेषब्रह्मैक्यम् अङ्गीकृतं। तैः सजातीय विजातीय स्वगत भेदरूपविशेषाणां मिथ्यात्वस्वीकारात् स्वभिन्नाद्वैतं ब्रह्मणि भास्करादि इष्टं। चेतनाचेतनयोः औपाधिको वा स्वाभाविको वा भेदः भास्करादिना स्वीकारात् स्वभावतः द्रव्यैक्यप्रयुक्तः अभेदोऽपि ब्रह्मणि तदिष्टः। अस्माभिस्तु विशिष्टैक्यमुच्यते। लोके तावत् वस्तूनां विशेषणविशेष्यविवेके सति विशिष्टम् एकम् इत्येव व्यवहारः क्रियते भेदसत्त्वेपि, न तु द्वे इति व्यवहारः। तद्वत् ब्रह्मापि स्वभिन्न नाना चेतनाचेतन विशिष्टं सदैव एकम् इत्येव व्यवह्रियते श्रुतिषु, न तु द्वे इति, नापि नाना इति व्यवह्रियते। तथा च द्वैतं नाम द्विता, द्वयोः भावः द्विता, द्विता एव द्वैतं, न द्वैतम् अद्वैतं। विशिष्टस्य अद्वैतं विशिष्टाद्वैतं। विशिष्टे द्वित्वस्य अभावः पर्याप्तिसम्बन्धेन अभावः विवक्षितः। जीवेश्वरौ इति व्यवहारे द्वित्वं पर्याप्तिसम्बन्धेन स्यात्, जीवे ईश्वरे च। एवम् अचिदीश्वरौ इति व्यवहारेऽपि द्वित्वं पर्याप्तिसम्बन्धेन स्यात्, किन्तु विशिष्टवेषेण निर्देशे द्वित्वं न भवति पर्याप्तिसम्बन्धेन। चेतनाचेतनविशिष्टं ब्रह्म इति विशिष्टवेषेण निर्देशे द्वित्वं पर्याप्तिसम्बन्धेन नास्ति। अतः त्रित्वादिकं तु सुतरां न भवति, अतः एकत्वसङ्ख्या एव भवति। अतः विशिष्टाद्वैतम् एवं रूपं भवति। विशिष्ट अभेदः इत्यपि वक्तुं शक्यते इति। अत्र तत्त्वमेकम् इत्यादि प्रमाणवाक्येषु उक्तम् एकत्वं तावत् सङ्ख्याविशेषरूपं न भवति। सङ्ख्याविशेषरूपस्य तस्य सर्ववस्तुसाधारण्येन अव्यावर्तकत्वात् तत्कथनं व्यर्थम् इति। अतः एकमात्रवृत्तिधर्मवत्वपर्यवसितम् इदम् एकत्वं स्वसजातीयनिष्ठ भेदप्रतियोगिता अनवच्छेदकीभूत एकमात्रवृत्तिधर्मवत्वम् इत्यर्थे पर्यवस्यति। एकमात्रवृत्तित्वं नाम भेदविशिष्टान्यत्वं, स्वप्रतियोगिवृत्तित्व स्वसामानाधिकरण्य उभयसम्बन्धेन भेदविशिष्टान्यत्वम् एव एकमात्रवृत्तित्वं। ब्रह्मगतं तद्व्यक्तित्वम् एतादृशं भवति। भेदविशिष्टं न भवति, भेदविशिष्टान्यत् भवति। भेदपदेन चेतनभेदः यदि स्वीक्रियते, अचेतनभेदो वा यदि स्वीक्रियते, तर्हि
तत्प्रतियोगी चेतनः अचेतनं वा तद्वृत्तित्वं ब्रह्मगत एकत्वे नास्ति, ब्रह्मगत तद्व्यक्तित्वे नास्ति। यद्यपि स्वसामानाधिकरण्यमस्ति, भेदपदेन चेतनभेदो वा अचेतनभेदो वा यदि गृह्यते तर्हि तदधिकरणवृत्तित्वं, तदधिकरणं ब्रह्म, तद्वृत्तित्वं ब्रह्मगत तद्व्यक्तित्वे भवति। तथापि स्वप्रतियोगिवृत्तित्वसम्बन्धेन भेदविशिष्टत्वं नास्ति, अतः भेदविशिष्टान्यत्वम् आगतम्। यदि भेदपदेन ब्रह्मभेदः एव स्वीक्रियते तर्हि अपि ब्रह्मनिष्ठ तद्व्यक्तित्वे भेदविशिष्टान्यत्वम् आयाति। भेदः ब्रह्मभेदः, तत्प्रतियोगिवृत्तित्वं, तत्प्रतियोगी ब्रह्म, तद्वृत्तित्वं ब्रह्मगते तद्व्यक्तित्वे भवति। अतः स्वप्रतियोगिवृत्तित्वसम्बन्धेन भेदविशिष्टत्वम् अस्ति, तथापि स्वसामानाधिकरण्यसम्बन्धेन भेदविशिष्टत्वं तत्र नास्ति। स्वं ब्रह्मभेदः स्वाधिकरणं न तु ब्रह्म स्वस्मिन् स्वभेदविरहात्, किन्तु प्रपञ्चः। तद्वृत्तित्वं ब्रह्मगत तद्व्यक्तित्वे नास्ति, अतः स्वप्रतियोगिवृत्तित्व स्वसामानाधिकरण्य उभयसम्बन्धेन भेदविशिष्टत्वं नास्ति इत्यतः भेदविशिष्टान्यत्वम् आयातम्। इदमेव एकमात्रवृत्तित्वं स्वसजातीयनिष्ठ भेदप्रतियोगिता अनवच्छेदकीभूत एकमात्रवृत्तिधर्मवत्वम् एव एकत्वम् अत्र विवक्षितं। साजात्यम् अशेष चेतनाचेतनविशिष्टत्वेन रूपेण। तथा च किं फलति? अशेषचेतनाचेतनविशिष्टनिष्ठः यः भेदः तत्प्रतियोगिता अनवच्छेदकः यः एकमात्रवृत्तिधर्मः तद्वत्वम् एव विशिष्टैक्यम् इति फलति। अशेषचेतनाचेतनविशिष्टम् इत्युक्ते अपृथक् सिद्धिसम्बन्धेन अशेषचेतनाचेतनविशिष्टं ब्रह्म, तन्निष्ठः भेदः न हि ब्रह्मनिष्ठतद्व्यक्तित्ववत् न इत्याकारकप्रतीतिसाक्षिकः भेदः। ब्रह्मनिष्ठतद्व्यक्तित्वस्य ब्रह्मणि सत्त्वात्, किन्तु अन्यः भेदः प्रपञ्चनिष्ठ घटादिनिष्ठ तद्व्यक्तित्ववत् भेदः। तत्प्रतियोगिता अवच्छेदकं घटादिनिष्ठ तद्व्यक्तित्वं, तादृशभेदप्रतियोगितावच्छेदकं घटादिनिष्ठ तद्व्यक्तित्वं, तदनवच्छेदकं ब्रह्मनिष्ठ तद्व्यक्तित्वं, तच्च एकमात्रवृत्तिधर्मरूपं भवति। तादृशधर्मवत्वं ब्रह्मणि अस्ति इति इदमेव ब्रह्म विशिष्टैक्यं नाम। अत्र शङ्का भवति, सर्वचेतनाचेतन विशिष्टनिष्ठ इत्यादि उक्तं किल। सिद्धान्ते देव्याः अपि जगदुपादानत्वं स्वीक्रियते, लक्ष्म्याः अपि जगदुपादानत्वम् अङ्गीक्रियते। अतः सर्वचेतनाचेतनविशिष्टत्वं तस्याः अपि आवश्यकम्। अतः अशेषचेतनाचेतनविशिष्टेत्यनेन देव्याः ग्रहणे तन्निष्ठभेदः ब्रह्मनिष्ठतद्व्यक्तित्ववद्भेदः, तत्प्रतियोगिता अवच्छेदकमेव भवति ब्रह्मनिष्ठतद्व्यक्तित्वं, न तु तादृशभेदप्रतियोगिता अनवच्छेदकम्। अतः एतादृशभेदप्रतियोगिता अनवच्छेदक एकमात्रवृत्तिधर्मवत्वं ब्रह्मणि उपपादयितुं न शक्यते किल इति चेत् सत्यं। ब्रह्मणि एकत्वस्य निर्वाहार्थं स्वेतरसर्ववस्तुविशिष्टैक्यम् एव अत्र विशिष्टैक्यम् इत्यनेन विवक्षणीयम्। स्वेतरसर्ववस्तुविशिष्ट ऐक्यं, वैशिष्ट्यम् अपृथक् सिद्धिसम्बन्धेन। एवञ्च देव्याः अपि ब्रह्म अपृथक् सिद्धविशेषणत्वं स्वीक्रियते। अतः स्वेतरसर्ववस्तुविशिष्टं ब्रह्म भवति। देवी तु स्वेतरसर्ववस्तुविशिष्टेत्यनेन ग्रहीतुं न शक्यते। स्वेतरसर्ववस्तुषु ब्रह्मापि अन्तर्गतं। ब्रह्मणः अपृथक् सिद्धविशेषणत्वं नास्ति देव्यां ब्रह्मविशिष्टत्वं नास्ति। अतः स्वेतरसर्ववस्तुविशिष्टेत्यनेन ब्रह्मैव स्वीकर्तव्यम्। तन्निष्ठभेदप्रतियोगिता अनवच्छेदकीभूतः
एकमात्रवृत्तिधर्मः ब्रह्मनिष्ठतद्व्यक्तित्वं तद्वत्वम् आदाय विशिष्टैक्यम् उपपादनीयम्। अत्र शङ्का पुनः भवितुमर्हति। स्वेतर सर्ववस्तु विशिष्टैक्यम् इत्यस्य कः अर्थः? स्वेतर सर्ववस्तु विशिष्ट निष्ठभेद प्रतियोगिता अनवच्छेदकीभूत एकमात्रवृत्तिधर्मवत्वम् इति किल। तत्र स्वपदेन ब्रह्मदेव्युभयं यदि गृह्यते तर्हि स्वेतर सर्वपदेन प्रपञ्च एव ग्राह्यः। चेतनाचेतन जातं वस्तु जातं, चेतनाचेतनात्मक वस्तु जातमेव स्वेतर सर्वपदेन ग्राह्यं, स्वेतर सर्वेत्यनेन धर्तव्यं। तद्विशिष्टत्वम् अपृथक् सिद्धि संबंधेन तद्विशिष्टत्वं ब्रह्मणः देव्याश्च संभवति। तथा च स्वेतर सर्वविशिष्टेत्यनेन यदि ब्रह्म स्वीक्रियते तर्हि तन्निष्ठभेदप्रतियोगिता अनवच्छेदकत्वं ब्रह्मगत तद्व्यक्तित्वे संभवति। किन्तु स्वेतर सर्वविशिष्टेत्यनेन यदि देवी गृह्यते तर्हि तन्निष्ठः भेदः ब्रह्मगत तद्व्यक्तित्ववद्भेदः, तत्प्रतियोगिता अवच्छेदकमेव ब्रह्मगतं तद्व्यक्तित्वं भवति। अतः ब्रह्मणि कथं तादृश एकत्वस्य निर्वाहः इति शङ्का पुनः भवति। इयञ्च शङ्का स्वपदेन ब्रह्मदेव्युभयस्य ग्रहणे। अस्याः शङ्कायाः परिहारः एवम् उच्यते। स्वेतर आपाततः इयं शङ्का कृता। स्वेतर सर्वविशिष्टत्वं यद्यपि उभयोः संभवति, स्वपदेन ब्रह्मदेव्युभयग्रहणे स्वेतर सर्वविशिष्टत्वम् उभयोः संभवति, तथापि तादृशविशिष्टनिष्ठ भेदप्रतियोगिता अनवच्छेदकत्वं कुत्रापि एकमात्रवृत्तिधर्मे न प्रसिद्ध्यति इति। यतः स्वेतर सर्वविशिष्ट इत्यनेन ब्रह्मवत् देव्यपि ग्रहीतुं शक्यते। स्वेतर समस्त विशिष्टेत्यनेन देव्यपि ग्रहीतुं शक्यते। देवीनिष्ठभेद प्रतियोगिता अवच्छेदकत्वमेव ब्रह्मगततद्व्यक्तित्वे भवति, तदनवच्छेदकत्वं नास्ति। अतः तादृशविशिष्टनिष्ठभेदप्रतियोगिता अनवच्छेदकत्वं क्वचिदपि एकमात्रवृत्तिधर्मे न प्रसिद्ध्यति इति। यद्यपि ब्रह्मणि विद्यमानः यः भेदः तत्प्रतियोगिता अनवच्छेदकत्वं ब्रह्मगततद्व्यक्तित्वे भवति, परन्तु अत्र स्वेतर सर्वविशिष्टत्वव्यापकत्वं किल विवक्षितं। यत्र यत्र स्वेतर सर्वविशिष्टत्वं तत्र सर्वत्र विद्यमानः एकमात्रवृत्तिधर्मः अप्रसिद्धः इति उच्यते। स्वपदेन ब्रह्मदेव्युभयग्रहणे स्वेतर विशिष्टत्वं यथा ब्रह्मणि भवति तथा देव्यामपि भवति। तत्र च ब्रह्मनिष्ठ एकत्वं नास्ति, ब्रह्मनिष्ठ तद्व्यक्तित्वं नास्ति। अतः व्यापकत्वभङ्गः भवति। तस्मात् स्वेतर सर्वविशिष्टनिष्ठ भेदप्रतियोगिता अनवच्छेदकत्वं क्वचिदपि एकमात्रवृत्तिधर्मे न प्रसिद्ध्यति इति न दोषः। एवञ्च स्वपदेन ब्रह्म गृहीत्वा स्वेतर सर्वविशिष्ट ब्रह्मनिष्ठ भेदप्रतियोगिता अनवच्छेदकत्वं ब्रह्मगततद्व्यक्तित्वे भवति इति उक्त्वा विशिष्टैक्यम् उपपादनीयम् इति अभिप्रायः। अतः परम् अन्यथा एकत्वव्यपदेशस्य इतरनिषेधस्य च ब्रह्म एकमेव सत्यम् इतरत् अन्यथा समस्तप्रमाणसंक्षोभप्रसङ्गात् इति अग्रिमा पङ्क्तिः। एकत्वव्यपदेशः विशिष्टैक्यादिविवक्षया एव न तु स्वरूपैक्यविवक्षया इति प्रागुक्तम्। एवं तदितरनिषेधः अपि ब्रह्म अपृथक्सिद्धविशेषणतारहित वस्त्वन्तर अभावाभिप्रायकः इत्यपि उक्तम्। यदि एकत्वव्यपदेशः इतरनिषेधश्च ब्रह्म एकमेव सत्यम्
अन्यत् सर्वं मिथ्या इति एतदभिप्रायकौ स्यातां तर्हि समस्तप्रमाणसंक्षोभप्रसङ्गः इति उच्यते। कथं समस्तप्रमाणसंक्षोभप्रसङ्गः इति चेत् पृथगात्मानं प्रेरितारञ्च मत्वा एवं ज्ञाज्ञौ द्वौ अजौ ईशनीशौ द्वासुपर्णा सयुजा सखाया यस्यात्मा शरीरं यस्य पृथिवी शरीरं यस्य तमः शरीरं संयुक्तमेतत् क्षरमक्षरञ्च क्षरं प्रधानममृताक्षरं हरः क्षरात्मानावीशते देव एकः प्रधानञ्च पुमांश्चैव सर्वभूतात्मभूतया विष्णुशक्त्या महाबुद्धे वृतौ संश्रयधर्मिणौ इत्यादि शास्त्राणां बहूनां व्याकोपप्रसङ्गः। एवं नाहमीश्वरः घटः सन् पटः सन् इत्यादि प्रत्यक्षाणाम् अपि व्याकोपप्रसङ्गः। एवं किञ्चिज्ञत्व सर्वज्ञत्व सावद्यत्व निरवद्यत्वादि लक्षण विरुद्ध धर्माध्यासरूप लिंगेन यानि अनुमानानि भवन्ति प्रपंच ब्रह्मणोः भेदानुमानानि तेषामपि व्याकोपप्रसङ्गः। यतः एतैः सर्वैः प्रमाणैः चेतनाचेतनापेक्षया ब्रह्मणि स्फुटं भेदः प्रतिपाद्यते। एवं शरीरात्मभावः अपि प्रपञ्चब्रह्मणोः प्रतिपाद्यते। यस्यात्मा शरीरं यस्य पृथिवी शरीरं यस्य तमः शरीरम् इत्यादि शास्त्रैः। अतः एकत्वव्यपदेशः बहुप्रमाणविरोधात् स्वरूपैक्यपरः न भवति, किन्तु विशिष्टैक्यपरः इत्येव वक्तव्यम्। अतः निषेधोऽपि अब्रह्मात्मकं वस्तु निषेधति। ब्रह्म अपृथक् सिद्ध विशेषणता रहित वस्त्वन्तरं निषेधति इत्येव अङ्गीकरणीयम् इति। इदमेव च इत्थं भूतं सामान्यतः प्रमाविषयतया विशेषतः प्रकर्षेण मेयतया च प्रमेयमुक्तम्। तत्त्वशुद्ध्यर्थम् अयं ग्रन्थः उपक्रान्तः इति उक्तम्। अस्मिन् ग्रन्थे प्रमेयाभिधानप्रतिज्ञा अनुपपन्ना इति शङ्कायाम् इदं वाक्यम् अवतीर्णम्। इदमेव च इत्थं भूतं प्रमेयमुक्तम् इति। इदमेव ब्रह्म एव अशेषचेतनाचेतन प्रकारी भूतम्। इत्थं भूतम् अशेषचेतनाचेतन विशिष्टम् अपृथक् सिद्धिसम्बन्धेन अशेषचेतनाचेतन विशिष्टम् सामान्यतः विशेषतश्च मेयम् उक्तम्। सामान्यतः इत्यस्य सर्ववस्तुसाधारणरूपेण इत्यर्थः। सर्ववस्तुसाधारणरूपेण प्रमेयमुक्तम्, विशेषतोऽपि प्रमेयमुक्तम् इति। आत्मशरीरेन्द्रियार्थबुद्धिमनः प्रवृत्तिदोषप्रेत्यभाव फलदुःखापवर्गास्तु प्रमेयम् इति न्यायसूत्रोक्त द्वादशमात्रवृत्तिरूपेण ब्रह्म एकमेव प्रमेयमुक्तम् इति। अत्र सामान्यतः इत्यस्य सर्ववस्तुसाधारणरूपेण इति अर्थः उक्तः। सर्ववस्तुसाधारण रूपं किम् इति चेत् प्रमाविषयत्वम्। प्रमाविषयत्वम् एव सर्ववस्तुसाधारणं रूपं। सामान्यतः इत्यत्र तसि प्रत्ययार्थः अभेदः, स च प्रमाविषयतायाम् अन्वेति। अतः सामान्यरूपं यत् प्रमाविषयत्वं तद्विशिष्टम् इत्यर्थः। सर्ववस्तुसाधारण अभिन्नं यत् प्रमाविषयत्वं तद्वत् इदं ब्रह्म। एवं विशेषतोऽपि न्यायसूत्रोक्त द्वादश मात्रवृत्ति रूपविशिष्टमपि भवति इदं ब्रह्म। प्रकर्षेण मेयतया च इति उक्तम्। मेयत्वे प्रकर्षसामानाधिकरण्यम् अस्ति इत्युक्ते प्रकर्षाधिकरणे मेयत्वमस्ति। प्रमेये प्रकर्षः वर्तते। ब्रह्माख्ये प्रमेये प्रकर्षः वर्तते। प्रकर्षः किं रूपः इति चेत् प्रकृतिसम्बन्धनिवृत्तिप्रयोजकज्ञानविषयत्वरूपः प्रकर्षः वर्तते ब्रह्मणि। ब्रह्मणः ज्ञानेन
प्रकृतिसम्बन्धः निवर्तते। अतः प्रकृतिसम्बन्धनिवृत्तिं प्रति ब्रह्मज्ञानं प्रयोजकं। प्रकृतिसम्बन्धनिवृत्तिप्रयोजकं यत् ज्ञानं ब्रह्मज्ञानं तद्विषयत्वम् एव ब्रह्मणि विद्यमानः प्रकर्षः। एतादृशप्रकर्षः प्रमाणावगतः। यदज्ञानात् संसारः यज्ञानात् तन्निवृत्तिः तत्प्रमेयम् मुमुक्षुभिः प्रकर्षेण मेयत्वात् इति उक्तं श्रीन्यायपरिशुद्धौ। एवं यद्विषयेण भ्रमेण संसरामः यद्विषयेण च तत्त्वज्ञानेन अपवृज्येम हि तदिह नः प्रकर्षेण मेयम् इत्यपि तत्रैव ग्रन्थे दर्शितम्। अतः तदनुरोधेन अत्र ब्रह्मणि विद्यमानः प्रकर्षः प्रकृतिसम्बन्धनिवृत्तिप्रयोजकज्ञानविषयत्वरूपः इति अवगम्यते। अतः प्रकर्षेण मेयतया प्रमेयमुक्तम्। तदन्तर्गतञ्च सर्वं द्रव्याद्रव्यात्मना विभक्तम् इति अग्रिमा पङ्क्तिः। प्रमेयान्तर्गतं सर्वमपि द्रव्यम् अद्रव्यञ्चेति द्वेधा विभक्तं। प्रमेयं द्विविधं द्रव्यम् अद्रव्यञ्च इति। तत्र द्रव्यं नाम किम् इति चेत् द्रव्यस्य लक्षणमुच्यते उपादानं द्रव्यम् अवस्थाश्रयः उपादानम् इति। उपादानत्वं द्रव्यस्य लक्षणं। किं नाम उपादानत्वम् अवस्थाश्रयत्वम् इति उच्यते। अवस्था नाम आगन्तुकः अपृथक् सिद्धधर्मः। आगन्तुकत्वं नाम जन्यत्वमात्रं न स्वाश्रय समानकालिक प्रागभावप्रतियोगित्वम् इति उच्यते। प्रकृतिरूपद्रव्ये अवस्थाश्रयत्वमस्ति उपादानत्वमस्ति। अतः तत्र समन्वयः। अवस्था नाम अपृथक् सिद्धधर्मः इत्येव नोच्यते। आगन्तुकः अपृथक् सिद्धधर्मः अवस्था इति उच्यते। तत्र आगन्तुकत्वं नाम स्वाश्रयसमानकालिकप्रागभावप्रतियोगित्वं। घटादौ घटत्वाद्यवस्थावत्वमादाय समन्वयः कर्तव्यः। घटत्वावस्था स्वाश्रय समानकालिकप्रागभावप्रतियोगिनी भवति। घटत्वावस्थायाः आश्रयः मृत् तत्समानकालिकः प्रागभावः घटत्वावस्था प्रागभावः तत्प्रतियोगित्वं घटत्वे अस्ति इति घटत्वरूपाम् अवस्थाम् आदाय समन्वयः कर्तव्यः। घटत्वाद्यवस्थासु आगन्तुकत्वमस्ति एवं अपृथक् सिद्धत्वमपि अस्ति। घटाद्यपृथक् सिद्धधर्मः घटत्वादिः। अतः तादृशधर्मवत्वं तादृश अवस्थावत्वम् आदाय घटादेः घटादौ लक्षणसमन्वयः। आगन्तुक इत्यस्य अनुक्तौ शब्दादौ अतिव्याप्तिः स्यात् अपृथक् सिद्धधर्मवत्वस्य तत्र सत्त्वात्। अपृथक् सिद्धधर्मः प्रमेयत्वादिः तद्वत्वमादाय शब्दादौ अतिव्याप्तिः। तद्वारणाय आगन्तुकत्वम् अपि धर्मे विशेषणम्। आगन्तुकत्वं यदि जन्यत्वमात्रं स्यात् तर्हि शब्दादौ अतिव्याप्तिः तदवस्थैव। शब्दादौ अपि शक्तिः स्वीक्रियते कारणत्वस्थाने शक्तिः स्वीक्रियते इति पक्षः वर्तते। अतः जन्यः यः अपृथक् सिद्धधर्मः इत्युक्ते शक्तिः अपि भवति। तद्वत्वमादाय शब्दादौ अतिव्याप्तिः तदवस्था। अतः आगन्तुकत्वं नाम स्वाश्रयसमानकालिकप्रागभावप्रतियोगित्वम् इति विवक्षितम्। अद्रव्येषु शब्दादिषु शक्तेः सहजत्वमेव। अतः स्वाश्रयसमानकालिकप्रागभावप्रतियोगित्वं नैव सम्भवति तस्याः इति आगन्तुकत्वविशेषणस्य सार्थक्यम्। अपृथक् सिद्धत्वस्य विशेषणस्य किं प्रयोजनम् इति चेत् शब्दादौ अतिव्याप्ति तादवस्थ्यवारणायैव अपृथक् सिद्धत्वनिवेशः। तदनिवेशे आगन्तुकधर्मवत्वं शब्दादौ अस्ति। आधेयतासम्बन्धेन गगनादिमत्वमस्ति। गगनादेः आगन्तुकत्वं कथम् इति चेत् स्वाश्रयीभूतब्रह्मनिष्ठप्रागभावप्रतियोगित्वात् आगन्तुकत्वं।
गगनादेरपि आश्रयः ब्रह्म ब्रह्मणः जगदाधारत्वात् तन्निष्ठप्रागभावः गगनप्रागभावः गगनस्यापि जन्यत्वात् तत्प्रतियोगित्वं तादृशप्रागभावप्रतियोगित्वं गगने अस्ति इत्यतः गगनस्यापि निरुक्तम् आगन्तुकत्वम् अक्षतम् आधेयतासम्बन्धेन गगनवत्वं शब्दे अस्ति इत्यतः शब्दे अतिव्याप्तिः तदवस्था तद्वारणाय अपृथक् सिद्धत्वं विशेषणं धर्मे अपृथक् सिद्धत्वं गगनस्य नास्ति अतः न दोषः न अतिव्याप्तिः इति। अत्र पुनः शङ्का स्यात् गगनमपि ब्रह्म अपृथक् सिद्धमेव किल यद्यपि न शब्द अपृथक् सिद्धं तथापि गगनं ब्रह्म अपृथक् सिद्धमेव अतः अपृथक् सिद्धत्वविशेषणे दत्तेपि अतिव्याप्तिः तदवस्था इति चेत् उच्यते अपृथक् सिद्धिसम्बन्धेन आगन्तुकधर्मवत्वम् एव लक्षणतया विवक्षितम् अपृथक् सिद्धिसम्बन्धेन गगनवत्वं शब्दे नास्ति यद्यपि आधेयतासम्बन्धेन गगनवत्वम् अस्ति तथापि अपृथक् सिद्धिसम्बन्धेन गगनवत्वं नास्ति अतः न तत्र अतिव्याप्तिः। धर्मे अपृथक् सिद्धत्वविशेषणं यत् मूले दत्तं तत्तु तात्पर्यग्राहकमेव एतादृशसम्बन्धतात्पर्यग्राहकम् इति विवक्षितम्। अवस्थाश्रयः उपादानम् इति अतथाभूतम् अद्रव्यम् अपृथक् सिद्धि सम्बन्धावच्छिन्न आगन्तुकधर्मत्वावच्छिन्न अवच्छेदकताक प्रतियोगिताक भेदवत् अपृथक् सिद्धि सम्बन्धेन आगन्तुकधर्मरहितम् अद्रव्यम् इति विवक्षितम्। शब्दादिकम् अद्रव्यम् तत्र आगन्तुकधर्मः अपृथक् सिद्धिसम्बन्धेन नास्ति इति तत्र समन्वयः। एवञ्च द्रव्याद्रव्यात्मना प्रमेयं विभक्तम् इति एतावत्पर्यन्तं निरूपितम्।